श्री गुरुभ्यो नमः। हरिः ओम। विधिविहितस्य अनुवचनम् अनुवातः इत्युक्तं पूर्वमपि अभ्यासः अपि अस्ति। तत्र विध्यर्थ अर्थवाद अनुवाद वचनानां परस्पर विशेषः नास्ति इति अत्र पूर्वपक्षः। न अनुवाद अपुनरुक्तयोः विशेषः शब्दाभ्यासोपपत्तेः। अनुवाद पुनरुक्तयोः विशेषः कोऽपि नास्ति। यद् अनुवादमित्युच्यते अनुवादः पुनरुक्तिः इति द्वयमपि विशेष अभावात् शब्दाभ्यासः एव। अतः पुनरुक्तिः असाधुः साधुरनुवादः इत्यादि वक्तुं न शक्यते इत्यर्थः। अनुवादे अपि पुनरुक्तिरेव, अन्यत्र उक्तस्य पुनर्वचनं भवति इति पुनरुक्तिः। पुनरुक्तिरेव भवति, पुनः पुनः वचनम्। अतः पूर्वपक्षमिदं सूत्र अनुवाद पुनरुक्तयोः कोऽपि विशेषः नास्ति। अतः द्वयमपि असाधुरेव भवति। यथा पुनरुक्ति असाधु तदैव अनुवादो भी भवति इत्यर्थः। द्वयोरपि शब्दस्य चरितार्थत्वात् एकवचनेन एकत्र वचनेन एव अर्थः ज्ञातः इति पुनर्वचनं दुष्टं भवति तस्य निष्प्रयोजनत्वात्। न अनुवाद पुनरुक्तयो इति तत्र उत्तरमुच्यते सिद्धान्तिना। अत्र सिद्धान्तसूत्रमिति अस्ति, वस्तुतः पूर्वपक्षसूत्रमिदम्। शीघ्रतर गमन उपदेशवद् अभ्यासाद् न अविशेषः। पूर्वोक्तस्य निराकरणं, पूर्वपक्षस्य निराकरणम्। अनुवाद पुनरुक्तयोः अविशेषः इति न, वस्तुतः तयोर्विशेषः विद्यते इत्यर्थः। अनुवादस्य पुनरुक्तस्य च अर्थतः अभ्यासस्य विशेषप्रयोजनेन अनुवादः भवति। अर्थतः वाक्यतः एव भवेत् इति नियमः नास्ति। अनुवादः इत्युक्ते अर्थतः अपि भवितुमर्हति। कुतः? विशेषप्रयोजनाय अन्यत्र उक्तस्य अन्यत्र ग्रहणं भवति। अतः अर्थतः अपि अभ्यासस्य अनुवादः भवेत्। किन्तु पुनरुक्तौ तथा नास्ति। समाने एव समानशब्द अभ्यासः पुनरुक्तिर्भवति। अर्थतः अभ्यासः इति न, पुनरुक्तिरित्युक्ते समान अभ्यासः भवति, समानशब्दानाम् अभ्यासः। यदा शीघ्रतर गमन उपदेशवद् इति उदाहरणं, शीघ्रं शीघ्रं गच्छतु इति यदा वदामः तत्र शीघ्रशब्दस्य द्विरुक्तिः। शीघ्रं शीघ्रं गच्छतु, शीघ्रं गम्यताम् इति अभिप्रायः। तदर्थं शीघ्रतर गमन प्रेरणाय शीघ्रं शीघ्रं गम्यतु इत्युच्यते। एवं तत्र पुनरुक्तिर्भवति। सः अनुवादः इति वक्तुं न शक्यते। अतः शीघ्रं त्वरितं गम्यतु इति शब्दान्तरप्रयोगः तत्र नास्ति। शीघ्रं शीघ्रं गच्छतु इत्येव प्रयोगः भवति। शीघ्रतर गमन प्रेरणाय एवं एतादृशं वाक्यं भवति। एवमेव अत्रापि पुनरुक्ति
किमपि प्रयोजनाय प्रयोजनमुररीकृत्येव भवति इत्यर्थः। एवम् अन्यानि अपि वाक्यानि भवन्ति। सः वदति वदति इत्युक्ते निरन्तरं सः वदन्नेव अस्ति इत्यर्थः। पचति पचति पुनः पुनः पचति इति अर्थः। एवमेव ग्रामो ग्रामो रमणीयः इत्युक्ते सर्वेपि ग्रामाः रमणीयाः, तत्रस्थाः ग्रामाः सर्वेपि रमणीयाः इत्यर्थः। तत्र ग्रामो ग्रामो रमणीयः इति विशेषार्थप्रतिपादनाय। व्याप्त्यर्थं ग्रामो ग्रामो रमणीयः व्याप्त्या उच्यते। सर्वेषां ग्रामाणां ग्रहणाय ग्रामो ग्राम प्रतिग्रामम् इत्यर्थः। एवमेव बहवः वाक्याः भवन्ति। अति अतीव तिक्तं भवति चेत् तिक्तं तिक्तम् इदं भोजनं तिक्तं तिक्तम् अथवा मधुरं मधुरम् इत्यादि पुनरुक्तिरस्ति द्विरुक्तिरिः। तत्र विशेषार्थः प्रतिपादितः। अत्यन्तमधुरम् अत्यन्तस्वादिष्टं यदि भवति चेत् मधुरं मधुरं तिक्तं तिक्तम् इत्यादि प्रयोगः भवति। अतः एतत् सर्वम् अनुवातः इति न, स्तुतिनिन्दा विशेषविधिषु अधिकार विशेषप्रयोजनकारितया अत्र पुनरुक्तिर्भवति इति तत्र अर्थविशेषः स्वीकृतः। अतः पूर्वपक्षिणा यदुक्तम् अनुवातः पुनरुक्त्योः विशेषः नास्ति इति तन्न इत्यर्थः। शीघ्रतर गमन उपदेशादिवत् अत्र अभ्यासः क्रियते। अभ्यासः इत्युक्ते दुरुक्तिः पुनरुक्तिः तद् विशेषः एव। अतः अनुवादस्य अर्थः विधिविहितस्य पुनर्वचनं। पुनर्वचन अवसरे यदि आवश्यकता भवति चेत् वचनमेव पुनरुच्यते अनुद्यते, अन्यथा अर्थस्य अनुवादः पूर्वोक्तवचनान्तर्वर्ती यः अर्थः तात्पर्यं तस्यैव अनुवादः तदपि भवितुमर्हति। अनुवादे तु तादृशः इति तयोर्विशेषः गण्यः इति। अनन्तरम् उच्यते अस्य आह्निकस्य अन्तिमं सूत्रं मन्द्रायुर्वेद प्रामाण्यवच्च तत्प्रामाण्यम् आप्तप्रामाण्यात्। अत्र कश्चन विषयविशेषः प्रदर्शितः। शब्दप्रामाण्यं कुत्र कुत्र भवति इत्युक्ते यत्र सामान्यजनानां प्रयोगः तत्र तथैव भवति वा तत्र प्रकारान्तरेण भवति वा इति संशयः जायते। आप्तवचनमेव शब्दः, आप्तवचनम् आप्तोपदेशः। किन्तु यत्र आप्तोपदेशः न इति भाति अथवा आप्तस्यैव संशयः एष आप्तः वा न वा इति संशयश्चेत् तत्र किं भवेत् इति तदर्थमुच्यते मन्त्र आयुर्वेद प्रामाण्यवच्च तद् प्रामाण्यं तद् शब्दस्य तादृश प्रामाण्यम् उच्यते इति। अत्र भाष्ये किं पुनरायुर्वेदस्य प्रामाण्यं यद् तद् आयुर्वेदेन उपदिश्यते। आयुर्वेदस्य प्रामाण्यं कथं भवति इति किमपि कृत्वा इष्टमधिगच्छति इदं वर्जयित्वा अनिष्टं जहाति इति वचनम्। एतद् कृत्वा अथवा एतद् भुक्त्वा इष्टम् अधिगच्छति तद् अनुकूलं भवति इत्यर्थः पथ्यापथ्यविचारे। एतद् अनुकूलं भवति पथ्यं भवति, एतद् प्रतिकूलं भवति अतः अनिष्टं भवति इति तस्य वर्जनं कर्तव्यमिति वचनमस्ति। तस्य अनुष्ठाने तथा भावः तस्य सत्यता भवति। यदि आयुर्वेदवचनम् अनुसृत्य पथ्यापथ्यविचारं कृत्वा भुञ्जामश्चेत् तदस्माकम् अनुकूलाय भवति, नीरोगता भवति इति प्रत्यक्षमेव प्रमाणम्। अतः आयुर्वेदादिशास्त्राणां लौकिकविधया अपि आयुर्वेदादिशास्त्राणां प्रामाण्यम् अनुभवादेव ज्ञायते, तदा वक्तुं शक्यते इत्यर्थः।
अनन्तरम् एवमेव मन्त्राणामपि मन्त्रपदानां च विषभूत अशनि प्रतिषेधार्थानां प्रयोग अर्थस्य प्रामाण्यं तत्र उच्यते। मन्त्रैः मन्त्राणां प्रयोगः वेदेषु मन्त्राणां प्रयोगः दृश्यते, कर्मकाण्डे प्रयोगः दृश्यते। एवमेव रोगनिवारणार्थं विषादि निवारणार्थं च विषभूत अशनिरादि निवारणार्थं च मन्त्राणां प्रयोगः दृश्यते। मन्त्रप्रयोगानन्तरं तस्य फलमपि दृश्यते इत्यर्थः। मन्त्रप्रयोगानन्तरं दोषनाशः दोषनिवारणं भवति इति अनुभवात् जानीमः। अतः विषभूत अशनि इत्यादि प्रतिषेधार्थ मन्त्रस्य प्रयोगः यथा भवति तथैव अत्रापि प्रयोगः इति। मंत्र आयुर्वेद प्रामाण्याच्च तत् प्रामाण्यं शब्दानां प्रामाण्यम्। एतत् सर्वं किं कृतम् इति चेत् आप्त प्रामाण्याद् इति अन्तिमे उक्तम्। आप्त प्रामाण्याद् भवति। एतावत् पर्यन्तं शब्द प्रामाण्यं निरूप्य अन्ते यद् लक्षणमुक्तम् आप्तवचनं प्रमाणमिति अथवा आप्तोपदेशः शब्दः इति लक्षणमुक्तं तस्य निगमनमुच्यते अन्तिमे। तद् निश्चयः एवमस्ति आप्त प्रामाण्यम्। दोषं मन्त्राः बहवः सन्ति, प्रयोगात् विनियुक्ताः मन्त्राः सन्ति। ततः किं पुनराप्तानां प्रामाण्यम् इदं तदा उच्यते। आप्तानां प्रामाण्यं किम्? आप्तवचनं प्रामाण्यमिति, किन्तु आप्तानां प्रामाण्यं कुतः? सः आप्तः भवति वा न वा इति कथं ज्ञातुं शक्यते इत्यत्रापि संशयः। यतः आप्तप्रामाण्यात् तद्वचनं प्रमाणं भवति, किन्तु आप्तानां प्रामाण्यं कुतो भवति इत्युक्ते साक्षात्कृतधर्मता। आप्तानां लक्षणं किम्? आप्तः स आप्तः भवति, आचार्यः भवति, गुरुर्भवति इत्युक्ते तस्य लक्षणम् एवं भवति। साक्षात्कृतधर्मता तस्य अस्ति। स साक्षात्कृतः। साक्षात्कृतः इति अनुभविता भवति। यद् वचनमुच्यते तेन तस्य अनुभवः तस्य अस्ति इत्यर्थः, अनुभवकर्ता। एवं भूतदया तस्य दृश्यते आप्तस्य। सर्वेषु भूतेषु दया भवति, अहिंसकः स भवति। द्रोहे इच्छा तस्य नास्ति, लोभे इच्छा नास्ति, लोभी न भवति, द्रोही न भवति। भूतदया तस्य सामान्य स्वभावेन भवति इति भूतदया। यदा भूतार्थ चिख्यापयिषयेति एवं यथा तेन ज्ञातं तदैव व्याख्यातुमिच्छया वचनं वदति। यद् ज्ञातं तेनैव प्रकारेण तत्र किमपि परिवर्तनम् अकृत्वा एव स तद्वचनं वदति इत्यर्थः। एवं साक्षात्कृतधर्मा भवति सः, भूतदया अस्ति, यथा ज्ञातं यथार्थवक्ता इत्यस्य तथैव अर्थः। एवमेव वदति। एवं इदं हातव्यम्, इदमस्य हानिहेतुः, इदमस्य अधिगन्तव्यम्, इदमस्य अधिगमहेतुः इति भूतानि अनुकम्पन्ते। भूतेषु अनुकम्पा एव तत्र कारणं। भगवद्गीतायामपि अस्ति, भगवान् तु अनुकम्पया एव एतत् सर्वं वदति इति। एवम् अनुकम्पया ते इदं हातव्यम्, इदं त्यक्तव्यम्, इदमस्य हानिहेतुः, कथं त्यक्तव्यम्? अनेन हेतुना त्यक्तव्यम्, अनेन प्रकारेण साधनेन त्यक्तव्यम्। इदम् अधिगन्तव्यम्, इदं प्राप्तव्यम्, अनेन प्रकारेण प्राप्तव्यम् इत्यादि वचनं तस्य भवति इत्यर्थः। तेषां खलु वै प्राणभृतां स्वयम् अनवबुध्यमानानां नान्यदुपदेशात् अवबोधक कारणमस्ति। इयं स्थितिः प्राणभृताम्
अस्मदादीनाम् अस्मादृशानां स्वयम् अनवबुध्यमानानां स्वयम् अवबुद्धिः ज्ञानं नास्ति तेषां स्वयं ते सिद्धाः न सन्ति अतः अनवबुध्यमानानाम् उपदेशादेव अवबोधः भवति उपदेशः एव अवबोधकारणं भवति इत्यतः ते सामान्य जिज्ञासवः एतान् आप्तानाम् आश्रयणं कुर्वन्ति आश्रीयन्ते शिष्टः न शिष्टः इत्यपि वक्तुं शक्यते आप्तः इत्यर्थे प्राप्तः इत्यर्थः किन्तु लक्षणेन तद् ज्ञातव्यं शिष्टाः एव भवन्ति शिष्टाः तु आप्ताः एव भवन्ति भवति चेत् प्रमाणमित्युक्ते तत्र मन्त्रं कुतः प्राप्तं तदा अनुभूतं चेत् तदा कर्तुं शक्यते प्रमाणं भवति चेत् तदा कर्तुं शक्यते अनुभवकर्ता तदा भवति एव किन्तु उपायः केन ज्ञातः इति तत्र प्रश्नः कस्मात् ज्ञातः उपायः इति उपायं ज्ञात्वा एव अनन्तरं प्रयोगः भवति तदेव प्रामाण्यं किन्तु सर्वेषाम् अनुभवः भवति इत्यपि न कदाचित् अनुभवं विनापि प्रत्यक्ष अनुभवं विनापि कुर्मः अनन्तरं काले अनुभवः जायेत जनिष्यति अनुभवः तदपि भवति इदानीं न जातः किन्तु अनन्तरं जनिष्यति इति एवं आप्तः महान् उपकारकः भवति इत्यतः एवम् आप्तोपदेशः प्रमाणम् एवम् आप्ताः प्रमाणमिति वक्तव्यम् एतत् सर्वम् आप्तानां प्रमाणे कारणमुक्तमन्ते यदि आप्ताः प्रमाणत्वेन न स्वीक्रियन्ते चेत् अत्र शब्दप्रमाणमेव न भवति इति दोषः अतः अन्ते उक्तम् आप्तप्रामाण्यात् इति किन्तु अन्यदपि किञ्चित् उच्यते दृष्टार्थेन आप्तोपदेशेन आयुर्वेदेन अदृष्टार्थो वेदभागो अनुमातव्यः आप्तेन दृष्टार्थेन इदानीम् आयुर्वेदः प्रमाणम् इति साक्षात् जानीमः किन्तु यज्ञेन किं प्राप्यते स्वर्गकामो यजेत इति तस्य प्रमाणं न लभ्यते अतः वेदे एव आयुर्वेदः अपि वेदस्य एव भागः उपवेदः इत्युच्यते ऋग्वेदस्य उपवेदः भवति आयुर्वेदः इति आयुर्वेदे तु साक्षात् प्रमाणं लभ्यते रोगादि निवारणादिकं साक्षात् लभ्यते तेन किं वक्तव्यं यदि आयुर्वेदः साक्षात् प्रमाणं ततः वेदोऽपि तथैव प्रमाणमिति अत्र अधिदिशति कुतः आयुर्वेदस्य वेदान्तर्भूतत्वात् अथवा वेदाङ्गत्वात् यदि अंकं प्रमाणं भवति अंकी अपि प्रमाणम् अवश्यं भवेत् इति अतः उच्यते यद्यपि दृष्टार्थेन सर्वत्र वेद प्रामाण्यं न निश्चिनुमः निश्चेतुं न शक्नुमः तथापि दृष्टार्थेन आयुर्वेदादिना प्रमाणं ज्ञात्वा अदृष्टार्थे वेदे अपि तद् प्रामाण्यम् अनुसन्धातव्यं भवति अनुमातव्यं भवति एवं प्रमाणमिति आप्तप्रामाण्य हेतोः इति तत्रापि आप्तः अत्रापि आप्तः अत्र आयुर्वेदेपि आप्तः आप्तेन उक्तस्य प्रयोजनम् अस्माभिः अनुभूतम् अतः तत्र अपि आप्तवचनत्वादेव प्रामाण्यमिति अनुमितिर्भवति वेदः प्रमाणं वेदे प्रामाण्यमस्ति कुतः आप्तवचनात् आयुर्वेदवत् इति अनुमानं भवति अतः आयुर्वेदः अपि आप्तप्रामाण्यात् प्रामाण्यं भवति अनुभवेनापि अथवा आयुर्वेदादि अनुभवत् इति वक्तुं शक्यते एवम् अनुमातव्यं भवति इत्यर्थः लोके भूयानुपदेशाश्रयो व्यवहारः लौकिकस्यापि उपदेष्टुः उपदेष्टव्य अर्थज्ञानेन पर अनुजिगृक्षया यथाभूतार्थ चिख्यापयिषया च
प्रामाण्यं तद् परिग्रहात् आप्तोपदेशः प्रमाणम्। एवं लौकिकेऽपि लोकेऽपि एवमेव भवति। लोके कश्चन शिष्टः व्यक्ति उपकर्ता अन्येषाम् अनुजिगृक्षया अनुग्रहीतुम् इच्छया वचनं वक्ति। तदर्थं किमपि तेन यत् कर्तुं शक्यते तथा वदति सः। तद् परिग्रहानन्तरं तद् श्रुत्वा श्रोतारः तस्य फलं यथावद् प्राप्तुं शक्नुवन्ति। अनन्तरं प्रयोगं कृत्वा प्राप्तुं शक्नुवन्ति। एवमेव अलौकिकवचनेष्वपि लौकिकवचनेषु यथा अस्ति एवमेव अलौकिकवचनेषु अपि आप्तगुणवत्वात् तस्य वचनं प्रमाणं भवति इत्यर्थः। अतः एव आप्ताः वेदार्थानां द्रष्टारः प्रवक्तारश्च तेव आयुर्वेदप्रभृतीनाम् इति आयुर्वेदप्रामाण्यात् वेदप्रामाण्यं तथैव अनुमन्तव्यम्। अतः लौकिक अनुभवेन पारलौकिकस्य अनुभवः अनुमानविषयः भवति। लौकिक अनुभवस्य दृष्टान्तेन पारलौकिक अनुभव तदैव भवति इति दृष्टान्तेन भवति इत्यर्थः। वेदप्रामाण्यम् अनुमातव्यम् इत्यर्थः। एवं एतावत्पर्यन्तम् अत्र शब्दप्रामाण्ये निश्चयः अभवत्। एवं वेदानां नित्यत्वविषये अपि अत्र किञ्चित् उक्तं। वेदाः नित्याः एव भवन्ति। तेषाम् अर्थस्य तत्तत् कालेषु तथैव प्राप्यमानत्वादिति। एवं द्वितीय अध्याये प्रथम आग्निकं समाप्तम्। इतः परं द्वितीय अध्यायस्य द्वितीय आग्निके अत्रापि शास्त्रार्थः इतोपि रोचकतया वर्तते। एतावत्पर्यन्तं प्रमाणानां परीक्षा अभवत्, किन्तु अत्र 4 प्रमाणानि भवन्ति इति उक्तं। 4 प्रमाणानि। अन्ये तु वातिनः प्रमाणान्तरमपि इच्छन्ति। एवं चेत् 4 प्रमाणानि इति कथं वक्तुं शक्यते? प्रत्यक्षमेकमेव प्रमाणमिति चार्वाकाः। यद् दृश्यते तदेव अस्ति। यथा भौतिकवादिनां भवति तथैव चार्वाकाः प्रत्यक्षमेकमेव प्रमाणमिति वदन्ति। प्रत्यक्षम् अनुमानं च इति प्रमाणद्वयं बौद्धाः जैनाः एवं वैशेषिकाश्च तथा वदन्ति। प्रमाणद्वयमस्ति प्रत्यक्षम् अनुमानं चेति। प्रत्यक्षम् अनुमानं शब्दः प्रत्यक्षम् अनुमानं शब्दश्च इति सांख्ययोगौ सांख्याः योगिनश्च प्रमाणत्रयं वदन्ति। प्रत्यक्षम् अनुमानं शब्दश्च इति। एतेषां नैयायिकानां प्राचीन नैयायिकानां नव्यानां च द्वयोरपि प्रमाणचतुष्टयमस्ति। प्रत्यक्ष अनुमान उपमान शब्दाः इति। एवमेव अर्थापत्तिरपि प्रमाणमिति 5 प्रमाणानि सन्ति इति मीमांसकानां मध्ये एकः पक्षः प्रभाकरस्य। तो प्राभाकराः एवं वदन्ति शब्द प्रत्यक्ष अनुमान उपमान शब्द अर्थापत्तिरपि प्रमाणमिति। एवं वेदान्त एकदेशिनः अपि एवमेव अङ्गीकुर्वन्ति। 5 प्रमाणानि भवन्ति। तो भाष्यादौ अर्थापत्तिपर्यन्तमेव प्रमाणानां गणना दृश्यते इति तत्रापि एकदेशिनः तथा अस्ति। तो वेदान्त एकदेशिनः प्राभाकराः 5 प्रमाणानि वदन्ति। न 5 प्रमाणानि अपि तु 6 प्रमाणानि अनुपलब्धिरपि अभावोऽपि प्रमाणमिति भाट्ट वेदान्तिनः
भाटाः कुमारिलभट्ट अनुयायिनः मीमांसक दर्शने एवमेव वेदान्तिनः अपि एकदेशिनः तथा वदन्ति अनुपलब्धिरपि प्रमाणमिति। तो प्रत्यक्ष अनुमान उपमान शब्द अर्थापत्ति अनुपलब्धिः इति षट् प्रमाणानि इच्छन्ति। अनन्तरं ऐदिह्य संभव ऐदिह्यानि अपि प्रमाणानि भवन्ति इति पौराणिकाः। संभव ऐदिह्य अनुपलब्धिरित्युक्ते अभावस्यैव प्रमाणत्वेन, संभव इत्युक्ते यथा शतं भवति, 100 रूप्यकाणि भवन्ति, तत्र 50, 20, 30 एतत् सर्वम् अन्तर्भवति इति। महती परिमाणे लघुतर परिमाणम् अन्तर्भवति इत्यर्थः। तावानेव सम्भवः इति। अन्यस्य अन्यत्र सम्भवः, तत्र महती परिमाणे लघुतर परिमाणानाम् अन्तर्भावः भवति। यथा हस्तिभाते सर्वे अधः निमग्नाः इतिवत्, तत्र सम्भवः इत्युच्यते। सम्भव एव प्रमाणमिति। अनन्तरम् ऐदिह्यमपि प्रमाणम्। इदिह आसा, यदा महाभारतादौ कथा दृश्यते एवमेव कथा अपि प्रमाणं भवति इति। तथैव अस्मिन् वृक्षे, अस्मिन् अश्वत्थवृक्षे पिप्पलवृक्षे वा भूताः निवसन्ति, पिशाचः निवसन्ति इति लोकैरुच्यते। इदानीं पिशाचः न दृश्यन्ते, द्रष्टुं न शक्यते। भूताः भवन्ति, पिशाचः भवति, तद् द्रष्टुं न शक्यते। तथापि ऐतिह्यरूपेण तत्र स्वीक्रियते, तत्र अस्ति इत्येव स्वीक्रियते। रात्रौ गच्छति चेत् अनुभवः भवति, तथा अस्ति इत्येव वक्तव्यं, द्रष्टुं न शक्यते इति। अतः ऐतिह्यस्यापि प्रामाण्यं स्वीकुर्वन्ति पौराणिकाः। एवम् अनन्तरं तान्त्रिकाः भवन्ति। तान्त्रिकाः इत्युक्ते आगमवादिनः। वैष्णव आगमाः, शैव आगमाः, शाक्तेय आगमाः इति त्रिधा आगमाः भवन्ति। आगमवादिनः तान्त्रिकाः ते वदन्ति चेष्टिका अपि प्रमाणं, चेष्टा अपि प्रमाणमिति। चेष्टा इत्युक्ते अङ्गभाषा, अङ्गभाषा अपि प्रमाणं। ते मुद्रादीनां प्रयोगं कुर्वन्ति अङ्गभाषायाः, अङ्गभाषा अपि प्रमाणम् इति वदन्ति। यदा एवं करोति चेत् पानीयम् आवश्यकम् इत्यर्थः। अतः पानीयस्य मुद्रा भवति। यदा एवमेव एवं भवति चेत् किम्, अस्य द्वेषस्य मुद्रा एवं भवति, तथा न कर्तव्यमिति। एवं चेष्टिका, चेष्टा अपि प्रमाणं, मुद्राः अपि प्रमाणमिति आगमवादिनः वदन्ति। तदा तया मुद्रया अपि ज्ञातुं शक्यते। यदा मौनिनः मुद्रा अङ्गभाषया एव वदन्ति, अन्यैः तथा कार्यं कुर्वन्ति अपि तत् सर्वं ज्ञातुं शक्यते। अतः एवं प्रमाणानि अन्येपि, अन्येषामपि भेदः तत्र वर्तते, किन्तु एतानि प्रमाणानि सन्ति। अतः भवद्भिः केवलं 4 प्रमाणानि इत्युक्ते तद् सम्यक् न भवेत्। अतः प्रमाणसङ्ख्या परीक्षा इदानीम् आरभ्यते। अत्र अत्यन्तं रोचकतया एकैकस्य विषयः स्वीकृतः। प्रथमं पूर्वपक्षम्। अत्र पूर्वपक्षं सम्यक् लिखितमस्ति, पूर्वपक्षमेव वदति। न चतुष्टयम् ऐदिह्यार्थापत्ति सम्भवाभाव प्रामाण्यात् न चतुष्टयम्, प्रमाण चतुष्टयम् न। कुतः? ऐदिह्यस्य अर्थापत्तेः संभवस्य अभावस्य च प्रामाण्यत्वेन वादिभिः स्वीकारात् इत्यर्थः। ऐदिह्यं किमिति इदानीम् उक्तम्। अर्थापत्तिः किं भवति? एकत्र दृष्ट्वा तेन अर्थस्य आपत्तिः करोति। पीनोऽयं देवदत्तः दिवा न भुञ्जे
दिवा न भुञ्जे किन्तु पीनः स्थूलकायः, तदा चेत् रात्रौ भुञ्जते इति प्रत्यय आगच्छति, रात्रौ भुङ्क्ते सः। एवमेव एकम् अर्थं दृष्ट्वा तस्य कारणस्य आपत्तिं करोति, अर्थं दृष्ट्वा कार्यं दृष्ट्वा कारणस्य आपत्तिं करोति इति अर्थापत्तिः। तद्विना तस्य असम्भवः। रात्रौ भोजनं विना, दिवा अभुञ्जानस्य रात्रिभोजनं विना स्थूलत्व अनुभवति, पीनत्व अनुभवति। अतः दिवा अभुञ्जानस्य रात्रिभोजनं पीनत्वेन अर्थेन आपात्यते, ज्ञायते इत्यर्थः। एवं भवति तथा अर्थापत्तिः। अनन्तरं संभवः, इदानीं मया उक्तं संभवः कः इति, अभावप्रामाण्यम्। अभावस्यैव नाम अनुपलब्धिरिति। अभावः अपि प्रामाण्यमिति भाटवेदान्तिनः एकदेशिनः वदन्ति। तत् कथमित्युक्ते योग्यस्य अनुपलब्धिः प्रामाण्यं भवति। योग्यस्य घटस्य अत्र अनुपलब्धिः। यदि घटः अत्र भवेत् दृश्येत, घटः न दृश्यते इत्यतः घटस्य अनुपलब्धिं जानीमः। अनुपलब्धेरेव घटस्य अभावं जानीमः। कुतः? घटस्य अत्र दर्शने योग्यता अस्ति। यदि भूतले घटः अस्ति चेत् दृश्येत। कुतः? घटस्य दर्शनयोग्यता अस्ति। तस्य घटस्य रूपमस्ति, आकारः वर्तते, स्थूलः पदार्थः इत्यतः तस्य दर्शनयोग्यता अस्ति इत्यतः घटः यदि अस्ति चेत्, भूतले अस्ति चेत् दृश्येत इति अनुपलब्धिप्रमाणेन ज्ञायते। योग्यस्य अनुपलब्धिः अनुपलब्धिरित्युच्यते। अनुपलब्धिप्रमाणस्य परिभाषा एवं भवति, योग्यस्य अनुपलब्धिः, योग्यत्वे सति अनुपलब्धिः। एवमेव पिशाचः सन्ति चेत् दृश्येत इति वक्तुं न शक्यते। कुतः इत्युक्ते भूतपिशाचादीनां दर्शनयोग्यता नास्ति। ते तु स्थूलशरीरिणः न सन्ति, सूक्ष्मशरीरिणः, वायवीयशरीरिणः, वायुरूपेण एव भवन्ति ते। अतः तेषां दर्शनं न भवति। वायोः दर्शनं यथा न भवति तदेव, केवलम् अनुभवः जायते, स्पर्शरूपेण अनुभवः जायते भूतप्रेतादीनां, किन्तु तथा दर्शनं न भवति। अतः तेषाम् अयोग्यत्वात् अनुपलब्धिः, तत्र प्रमाणम्, अनुपलब्धिप्रमाणं न प्रवर्तते। यत्र योग्यता अस्ति अनुपलब्धिर्भवति चेत् तद् प्रमाणम् अनुपलब्धिप्रमाणेन ज्ञायते। तद् अग्रे पुनः चिन्तयामः एतत् सर्वं विस्तरेण। इदानीं सिद्धान्तसूत्रम् अनन्तरं भवति। शब्दे ऐदिह्य अनर्थान्तरभावादनुमाने अर्थापत्ति संभवा भावानर्थान्तर भावाच्च अप्रतिषेधः। अप्रतिषेधः पूर्वोक्तस्य प्रतिषेधस्य अभावः। पूर्वोक्त प्रतिषेधः कः? न चतुष्टयम् इति प्रतिषेधः कृतः, न प्रतिषेधः चतुष्टयस्य प्रतिषेधः न इत्यत्र अप्रतिषेधः। कुतः? कारणं किं? हेतुः शब्दे। इदानीं शब्दप्रमाणमस्ति। शब्दप्रमाणे ऐदिह्यस्य अंतर्भावः। ऐदिह्यं किं भवति? शब्दप्रमाणमेव भवति। एतैरुच्यते, आप्तैरेव उच्यते। तत्र भूतस्तिष्ठति, तस्मिन् वृक्षे भूतस्तिष्ठति इति वाक्यमेव प्रमाणम्। अतः ऐदिह्यस्य शब्दे अंतर्भावात् इति स्पष्टमुच्यते।
ऐतिह्यस्य शब्दे अन्तर्भावः तद्गतम् अनन्तरम् अनुमाने अर्थापत्ति संभव अभाव अनर्थान्तरभावाच्च अनुमाने शब्दः अर्थापत्तिः अन्तर्भवति अर्थापत्तिरित्युक्ते अनुमानवदेव भवति पीनत्वं दृष्ट्वा रात्रिभोजनम् अनुमीयते एवमेव भवति अतः अर्थापत्ति तत्र अन्तर्भवति अनुमाने अन्तर्भवति संभवोऽपि अनुमाने अन्तर्भवितुम् अर्हति अतः 100 रूप्यकाणि भवन्ति इति श्रुत्वा इति ज्ञात्वा तत्र 50 सर्वं भवति इति चिन्तयामः क्षणमेव ज्ञास्यामः अतः संभवोऽपि तत्र अनुमाने अन्तर्भवति तस्य पृथक् करणेन प्रयोजनं नास्ति एवं अभावः इति अर्थान्तरभावात् अभावः इति यदुच्यते अभावप्रामाण्यम् अनुपलब्धिर्प्रामाण्यम् एतदपि अनुमाने एव अन्तर्भवति कुतः योग्यः सन् घटः न उपलभ्यते इति प्रत्यक्षतः जानीमः योग्यः सन् घटः इदानीम् अत्र न दृश्यते अस्य को अर्थः घटः नास्ति इत्येव अर्थः अभावस्य तु साक्षात् प्रत्यक्षेणापि वक्तुं शक्यते प्रत्यक्षेणापि तस्य ज्ञानं भवति इति वक्तुं शक्यते अथवा अनुमानेन अस्तु किन्तु अर्थापत्ति संभव अभावानाम् अर्थान्तरभावात् इत्युक्ते अनुमानात् अर्थान्तरत्वं नास्ति अनर्थान्तरभावात् अर्थान्तरनि अनर्थान्तरभावात् अर्थान्तरत्वं नास्ति इत्यर्थः अनुमानमेव भवति अतः अप्रतिषेधः अतः सर्वं तत्र अन्तर्भवति इति कारणतः चतुष्टयमेव अंगीकार्यम् अर्थापत्तिरपि तत्रैव भवति संभवोऽपि भवति अभावोऽपि भवति सर्वं तत्र अन्तर्भवति सर्वं मिलित्य प्रमाणचतुष्टयं भवति पूर्वं प्रमाण उपमानादीनां सिद्धिर्पूर्वमेव अभवत् परीक्षा अभवत् इति तद् अंगीकृत्य उच्यते इदानीं प्रत्यक्षस्य अनुमानस्य उपमानस्य शब्दानां च परीक्षा अभवत् तद् सिद्धम् अस्माभिः अस्माकं दर्शने इतः परम् अग्रे ऐतिह्यादीनां प्रमाणानाम् अस्तित्वं श्रूयते केचन तदा वदन्ति किन्तु तान्यपि सर्वाणि प्रमाणानि अत्रैव अन्तर्भवन्ति इति अप्रतिषेधः चतुष्टयस्य अप्रतिषेधः इति तदा पूर्वपक्षे उत्तिष्ठते एवं मास्तु कथं तद् वक्तुं शक्यते तत्र अनुमाने अर्थापत्तिरन्तर्भवति इति न अतः अर्थापत्तेः प्रामाण्यपरीक्षा इदानीं क्रियते पूर्वपक्षसूत्रम् अग्रे अर्थापत्तिः अप्रमाणम् अनेकान्तिकत्वात् अर्थापत्तिम् अंगीकृत्य अर्थापत्तिः अनुमाने अन्तर्भवति इति वचनमुक्तम् इदानीम् एकैकस्य सूत्रस्य पूर्वसूत्रेण सम्बन्धः भवति पूर्वसूत्रे यत् उक्तं सिद्धान्तिना वा पूर्वपक्षिणा वा तत्र यः कोऽपि दोषः किमपि कश्चन अवसरः लभ्यते चेत् तद् स्वीकृत्य अग्रे पुनः प्रश्नः भवति अतः चान्स् तत्र अवसरः अस्ति वा न वा इति द्रष्टव्यम् एकस्मिन्नपि वचने अस्माकं सिद्धान्तस्य सिद्धिरस्ति वा न वा इति अत्यन्त सावधानेन भवितव्यम् अन्यथा शब्दान्तरकथने अपि दोषः भवेत् अतिरिक्तः एकः शब्दः प्रयुक्तः चेत् त्वरितमेव प्रतिवादी तं शब्दं गृहीत्वा पुनः पृच्छति तस्य अर्थः करोतु तथा यदा भवतु इति अतः महती आपत्तिः शास्त्रार्थसमये शब्दान्तरप्रयोगः एव न भवेत् एतत् सर्वसिद्धशब्दानामेव प्रयोगः भवेत् समीचीनं भवति अस्माभिः बहुवारम् अनुभूतम् एतत् सर्वम् एक नूतनशब्दप्रयोगे अनन्तरं स किमपि जिगृक्षया तथैव तिष्ठति नूतनशब्दप्रयोगे अत्रापि अस्ति अग्रे अनन्यशब्दप्रयोगे तयोः विवादः जायते अन्यशब्दस्य अर्थः अनन्यशब्दस्य अर्थः पुनः वक्तव्यः भवति अतः अत्र किमुक्तं
पूर्वं तु पूर्वक्षेण उक्तम् ऐतिह्यादीनां प्रामाण्यत्वम् अङ्गीकार्यं चतुष्टयमेव न भवति एतद् सर्वं प्रमाणं भवति इति। किन्तु तदा सिद्धान्तिना उक्तं न अनुमाने अर्थापत्ति इत्यादयः अन्तर्भवन्ति इति। तदा किं ज्ञायते सिद्धान्तिना अर्थापत्तेः प्रामाण्यं तावद् मात्रम् अङ्गीकृतं यत् तत्र अनुमाने नियोज्यते इति। अन्यथा अर्थापत्तिरेव नास्ति तद् प्रामाण्यमेव नास्ति इति वदेत्, किन्तु तथा न उक्तम्। अर्थापत्तिरस्ति तद् अत्र अनुमाने अन्तर्भवति इति। अतः अर्थात् किं ज्ञातम् अर्थापत्तेः प्रामाण्यं सिद्धान्तिना स्वीकृतमिति ज्ञातं पूर्वपक्षिणा। एवं ज्ञातं चेत् अत्र पृच्छति अर्थापत्तिः अप्रमाणम् अर्थापत्तिः प्रमाणमेव न भवति, भवता तु प्रमाणत्वेन स्वीकृत्य अनुमाने अन्तर्भावितमस्ति तदा प्रमाणत्वमेव न भवति चेत् अन्तर्भवनस्यापि प्रयोजनं नास्ति। अतः तथा मास्तु इति। अर्थापत्तिः अप्रमाणम् अनैकान्तिकत्वात्। अनैकान्तिकमिति एकता स्थितिर्नास्ति व्यभिचारितत्वात्। अनैकान्तिकस्य को अर्थः पूर्वमागतम् सव्यभिचारः अनैकान्तिकः इति लक्षणमस्ति। अनैकान्तिकः सव्यभिचारः व्यभिचारी भवति, एकत्र एकरूपेण भवति अन्यत्र अन्यरूपेण भवति, एकस्मिन् निश्चिते अपरमायादि अपरस्मिन् निश्चिते पुनः अन्यद् भवति इति तत्र व्यभिचारः येन केनापि प्रकारेण भवति चेत् अनैकान्तिकमित्युच्यते। यथा अत्र दृष्टान्तमेकं पश्यामः पूर्वपक्षिण अभिप्रायं ज्ञातुम्। असत्सु मेघेषु वृष्टिर्न भवति। सामान्येन यदि मेघाः न सन्ति चेत् वृष्टिर्न भवति। असत्सु मेघेषु वृष्टिर्न भवति। सत्सु भवति, यदि मेघाः सन्ति चेत् वृष्टिर्भवति इत्येतद् अर्थात् सामान्येन ज्ञातम्। अर्थापत्तिः मेघाः दृश्यन्ते अतः अग्रे वृष्टिर्भवति इति वक्तुं शक्यते। किन्तु सत्स्वपि च एकदा किन्तु मेघाः सन्ति दृश्यन्ते तदापि कदाचित् वृष्टिर्न जायते इत्यपि अस्ति। वायुना प्रेरिताः निवारिताः अन्यत्र नीताः भवन्ति मेघाः। यदा मेघाः अन्यत्र नीयन्ते तदा तत्र वृष्टिर्न भवति। मेघाः दृश्यमानाः अपि तत्र वृष्टिर्न भवति। एतत् सर्वं व्यभिचारे वर्तते। यदा पीनत्वमपि तस्य दिवान भुङ्क्ते रात्रौ तस्य भोजनमिति सामान्यव्यवस्था तस्मिन् काले। अद्यत्वे तु तादृशः कश्चन रोगः अस्ति, तस्य पीनत्वमेव भवति। भुञ्जानस्य अपि भवति, भोजनं विनापि पीनत्वम् आगच्छति, कश्चन रोगः वर्तते। अतश्चेत् स भुञ्जानः एव पीनत्वं प्राप्तवान् इति वक्तुं न शक्यते इति व्यभिचारः तत्र सर्वत्र भवति। अतः अर्थापत्ति नाम प्रमाणं न अनेकान्तिकत्वात् व्यभिचारात् इति सिद्धम्। इदानीं किं कर्तव्यं सिद्धान्तिना? पूर्वं वचनमेकमुक्तम् अनुमाने अर्थापत्तिरन्तर्भवति इति। अतः तत्सिद्ध्यर्थम् इदानीम् अर्थापत्तेः प्रामाण्यं साधनीयं भवति, अन्यथा पूर्वोक्तवचनं व्यर्थं स्यात्। एवमेव अस्ति। अर्थापत्तेः प्रामाण्यं न चेत् कथं वक्तुं शक्यते अन्तर्भवति इति? आचार्यस्य वचनं तु प्रमाणं भवति, तद् अन्यथा कर्तुं न शक्यते। एकवारं किञ्चित् उक्त्वा अनन्तरं तस्य परिवर्तनं क्रियते चेत् आचार्यत्वहानिः, प्रामाण्यहानिः। आचार्यत्वस्य आप्तत्वहानिर्भवति, प्रामाण्यहानिर्भवति। अतः तथा न वक्तव्यम्। इदानीम् अनुमाने अर्थापत्ति संभव अभावाः अन्तर्भवन्ति इत्युक्ते अनुमाने अन्तर्भवनाय एव अर्थापत्तेः प्रामाण्यम् ऐतिह्यस्य संभवस्य प्रामाण्यम् अभावस्य च प्रामाण्यम् एषितव्यं भवति। अतः अत्र तद् सर्वम् उच्यते। तद् पुनः आरभ्यते सिद्धान्तः। अनर्थापत्तो अर्थापत्त्यभिमानात् तत्र किमुच्यते? पूर्वपक्षस्य वस्तुतः अर्थापत्तौ अर्थापत्ति ज्ञानं न इत्युक्ते पूर्वपक्षिणा अर्थापत्ति लक्षणं सम्यक् न ज्ञातम्
इति सिद्धान्तिनाम् अभिप्रायः। अनर्थापत्तौ यदा अर्थापत्तिर्नास्ति, न अर्थापत्तिः अनर्थापत्तिः, तस्मिन् अनर्थापत्तौ, तस्याम् अनर्थापत्तौ अर्थापत्ति रहिते एव अर्थापत्ति अभिमानः भवतः, मिथ्या अभिमानः, सम्यक् न ज्ञातवान् भवान् अर्थापत्तेः लक्षणम्। तत्र किमर्थम् इदम् उच्यते, अत्र अर्थापत्तेः यदि ज्ञानं तत्र विशेष प्रतिपत्तिर्भवति, तदेव तत् ज्ञातुं शक्यते। अनन्तरसूत्रे एव तद् उच्यते, असदि कारणे कार्यं न उत्पद्यते इति एकः नियमः निश्चितः लौकिकः नियमः। कारणं विना कार्यं न उत्पद्यते इति। यत्र यत्र कार्यं तत्र तत्र कारणं भवति एव। कार्यपूर्वनियतवृत्ति कारणं भवति एव यदि कार्यं दृश्यते चेत्, तद् सः नियमः। अत्र अस्य नियमस्य यदि विरोधः क्रियते चेत् किं वक्तव्यं भवति? सदि कारणे कार्यं न उत्पद्यते इति वक्तव्यम्। विरोधश्चेत् कारणे सत्यपि कार्यं न उत्पद्यते इति, तस्य विरोधः भवति। इति यत्र कारणे सत्यपि कार्यं न उत्पद्यते तत्र किं कथं न उत्पद्यते इति अन्वेष्टव्यं भवति। पीनत्वादौ तदेव। सामान्यतः पीनत्वस्य कारणं किं? भोजनं। भोजनं भवति पीनत्वस्य कारणं। तो भोजने कृते पीनत्वम् आयाति इति सामान्येन ज्ञातं सर्वैः, तत् कारणमस्ति। किन्तु अत्र किं कार्यं दृश्यते, पीनत्वं दृश्यते, किन्तु भोजनं न दृश्यते। दिवा न भुङ्क्ते सा, अतः भोजनं न दृश्यते। तत्रैव अर्थापत्तेः प्रवृत्तिः इति ज्ञातं वा? केवलं सामान्यनियमेन यद् ज्ञायते, यत्र कार्यं भवति तत्र कारणमवधि भवति। कार्यस्य ज्ञाने कारणस्य ज्ञानमपि भवति इति नियमः सर्वेषां, वयं जानीमः तथा। किन्तु एकस्मिन् स्थाने कार्यं तु अवश्यं दृश्यते, तद् समीचीनमस्ति, किन्तु कारणस्य ज्ञानं न भवति, कुतश्चिदपि न भवति। तदा चेत् अर्थापत्तिः तत्र प्रवर्तते। प्रामाण्यं तदेव। कारणं विना कार्यं न भवति, किन्तु कारणं न दृश्यते। कारणम् अन्वेषणीयं। केन प्रमाणेन अन्वेषणीयं भवति? अर्थापत्ति प्रमाणेन अन्वेषणीयं भवति। तावत्पर्यन्तं तु संशयः एव। संशयस्य निश्चयार्थमेव प्रमाणापेक्षा। अर्थापत्तिः संशयेन। अर्थापत्तिः यः नियमः प्रसिद्धः, सर्वेषाम् अंगीकारः, सर्व तंत्र सिद्धान्तः इत्युक्तं खलु पूर्वं। सिद्धान्तः सर्वतंत्र सिद्धान्तः इति भवति। एषः अपि सिद्धान्तः किं? कार्यं यद् भवति कारणेन भवति, कारणात् कार्यं भवति। यदत् कार्यं तस्य कारणम् अवश्यं भवेत्, कारणं विना कार्यस्य उत्पत्तिर्न इति अस्ति नियमः, सर्वतंत्र सिद्धान्तः इति। किन्तु अत्र कार्यं दृश्यते, कारणं न दृश्यते। किमपि स्यात्, तस्य अन्वेषणं कर्तव्यमिति। अतः केन प्रमाणेन अन्विष्यते? अनुमानेन अन्विष्यते वा, शब्देन अन्विष्यते वा, अर्थापत्या अन्विष्यते वा, तावदेव। अस्तु, संशयः अस्ति एव। पक्षे सन्दिग्धसाध्यवान् एव पक्षः भवति, संशयः अस्ति एव। संशयं विना प्रमाणप्रवृत्तिः कुतः? यदि निश्चयश्चेत् प्रमाणप्रवृत्तिः आवश्यकता न। तत्तत् प्रमाणानाम् आवश्यकता तदेव भवति यदा संशयः जायते। अतः एव संशयस्य पूर्वं लक्षणं कृतम् अत्र परीक्षासमये संशयः पूर्वं परीक्षितः। कुतः? अत्र संशयस्य आवश्यकता अस्ति इति। संशयः भवति चेत् तदा अग्रे गन्तुं शक्यते, कर्तुं शक्यते। इदानीम् अनुमान अर्थापत्योः भेदः करणीयः, किन्तु अर्थापत्तिरपि प्रमाणमिति प्रथमं साध्यते। अनन्तरं चिन्तयामः अर्थापत्ति अनुमानयोः भेदः। अर्थापत्ति अनुमानयोः भेदः न अङ्गीक्रियते एतैः। अर्थापत्ति अनुमानयोः भेदः न अनुमाने अन्तर्भवति इति अनुमानस्य। किन्तु अर्थापत्ति प्रमाणं न इति पूर्वक्षिणा यदुक्तं,
तद् निराकृत्य अर्थापत्तेरपि प्रमाणत्वमस्ति इति इदानीम् उच्यते। अर्थापत्तेरपि प्रमाणत्वमस्ति, तद् अनुमाने अन्तर्भवति इत्युक्ते अस्माकं पृथक्तया अर्थापत्ति प्रमाणत्वेन न अङ्गीक्रियते, किन्तु अनुमान अन्तर्भूतमेव प्रमाणत्वेन अङ्गीक्रियते, अनुमानेनैव तस्य प्रमाणं भवति। तदनन्तरम् उच्यते अनर्थापत्तौ अर्थापत्ति अभिमानात्। अद्य इदानीं तु एवमेव तस्य अर्थापत्ति विषये ज्ञानं सम्यक् न भवति इत्यतः अनर्थापत्तौ अर्थापत्ति रहिते स्थाने अर्थापत्ति अभिमानः इति एवमेव भवति इत्यर्थः। अभावस्य हि भावः एवमेव अन्येषामपि भवति। न खलु असदि कारणे कार्यमुत्पद्यते तस्मात् न अनैकान्तिकी। अत्र पूर्वक्षिणा किमुक्तम्? अनैकान्तिकत्वात् इत्युक्तम्। अनैकान्तिकत्वम् अत्र न भवति। यत्र कार्यं कारणं विना न भवति, कारणं कारणे सत्येव कार्यं भवति इत्यत्र अनैकान्तिकत्वं नास्ति, व्यभिचारः नास्ति। एकत्र कारणं विना कार्यं भवति, अपरत्र कारणेन सह कार्यं भवति इत्यस्ति वा? यदि एवमस्ति तथा तु अनैकान्तिकता भवति, व्यभिचारः भवति, किन्तु तादृशः व्यभिचारः अस्मिन् न सिद्ध्यति एव। अदेव उक्तं पूर्वपक्षिणा वाक्यमेव दुष्टं वाक्यं भवति। अत्र दोषयुक्तः अर्थापत्तिः अप्रमाणम् अनैकान्तिकत्वात् इत्युक्तं। तद् अनैकान्तिकं न भवति। कुतः? कार्यकारणसम्बन्धात्। कार्यकारणनियमस्य व्यभिचारः कुत्रापि न दृष्टः इत्यतः तस्य अनैकान्तिकत्ववचनं दुष्टम् अप्रमाणं भवति, तद् स्वीकर्तुं न शक्यते। अतः असदि कारणे कार्यं कुत्रचित् उत्पद्यते चेत् तस्य नियमस्य व्यभिचारः इति वक्तुं शक्यते, किन्तु कारणं विना कार्यं न उत्पद्यते इति नियमः सिद्धः एव, व्यभिचारः एव नास्ति तत्र। अतः पूर्वपक्षिणा वचनं सम्यक् नास्ति इति। सदि कारणे निमित्त प्रतिबन्धात् कार्यं न उत्पद्यते इति तत्र योज्यते। यत्र यत्र कारणं तत्र तत्र कार्यम् इति न, इति नियमः न। यत्र यत्र कारणं तत्र तत्र कार्यं भवति वा? न भवति। यत्र यत्र कार्यं तत्र तत्र कारणं भवति। यत्र यत्र कार्यं तत्र तत्र कारणं भवति, किन्तु यत्र यत्र कारणं भवति तत्र तत्र कार्यं भवति इति नियमः अस्ति वा? नास्ति। नियमः तादृशी व्याप्तिर्नास्ति। कुत इत्युक्ते मृत्तिकायां सत्यामपि घट अनुत्पत्तिदर्शनात्। मृत्तिका सर्वत्र वर्तते, सर्वत्र घट उत्पद्यते वा? न। किन्तु उत्पन्ने घटे मृत्तिका तु अवश्यं भवति इति वक्तुं शक्यते। कार्ये उत्पन्ने कारणमस्ति इति व्याप्तिः। यत्र यत्र कार्यं तत्र तत्र कारणमिति, किन्तु यत्र यत्र कारणं तत्र तत्र कार्यमिति व्याप्तिर्न। कुतः इत्युक्ते कार्यनियतपूर्ववृत्ति कारणं भवति इत्युक्ते कार्य अभावेपि कारणस्य सत्त्वं भवति। अतः तादृशी व्याप्तिर्न साधयितुं शक्यते। एवमस्ति, अङ्गीकुर्मः। किन्तु पूर्वपक्षिणा अन्य प्रश्नः मध्ये योजितः। कार्यं तु दृश्यते, कारणमपि दृश्यते। सदि कारणे अपि निमित्त प्रतिबन्धात् कार्यं न उत्पद्यते इति वक्तुं शक्नुमः। कार्यं चिकीर्षयितुं प्रवृत्तः कश्चन देवदत्त आदयः, कार्यचिकीर्षा अस्ति, तस्य कर्तुम् इच्छा अस्ति, किन्तु निमित्तान्तर अभावात् अथवा प्रतिबन्धादिकमस्ति तस्य। कारणे सत्यपि कार्यं न भवति इति स्थितिः, किन्तु तत्र अस्य अर्थापत्तेः प्रवृत्तिर्न। यदि निमित्त प्रतिबन्धेन कार्यकारणसम्बन्धः तत्र त्यज्यते चेत् तत्र अर्थापत्ते प्रवृत्तिरेव नास्ति। अतः व्यभिचारः कथं भवितुमर्हति? निमित्त प्रतिबन्धः तत्र अस्ति इति कारणतः। अतः कारणधर्मोऽसौ न तु अर्थापत्तेः प्रमेयम्। ईदृश निमित्त प्रतिबन्धेन प्रतिबन्धसहितं यत् कारणं भवति तत्र अर्थापत्ते प्रवृत्तिर्नास्ति। इत्युक्ते व्याप्तेः प्रवृत्तिरेव नास्ति।
निमित्त प्रतिबंधात्। अतः निमित्त प्रतिबंधाः ये भवन्ति एव प्रमेयता अस्ति। अर्थापत्याः प्रमेयता कुत्र? सति कारणे यत्र कार्यम् उत्पद्यते तत्र अस्ति। अतः पीनत्वम् उत्पन्नं दृश्यते, कारणं न ज्ञातुं शक्यते इदानीं। तदा चेत् तस्यामवस्थायामेव अर्थापत्ति प्रवृत्तिः। अतः कार्यकारणसम्बन्धेन प्रवर्तते इति कथञ्चिदपि अनेकान्तिकत्वं नास्ति। अत्र अनेकान्तिकत्वम् अत्र नास्ति। मेघाः इतिवत् न, तथा अनेकान्तिकत्वं नास्ति इत्यर्थः। एवम् अग्रे एकः सूत्रः अस्मिन् विषये सूत्रमस्ति। तत्प्रामाण्ये वा न अर्थापत्य प्रामाण्यम् तद् प्रामाण्ये इत्युक्ते प्रतिषेधस्य प्रामाण्ये वा, प्रतिषेधस्य प्रामाण्ये। इदानीं पश्यन्तु कथं पूर्वपक्षिणः आशयं गृहीत्वा तत्र शास्त्रार्थः क्रियते इति तर्कः क्रियते। तद् प्रामाण्य अस्य को अर्थः? इदानीं सरलतया साक्षात् पश्यामः। प्रतिषेधः इत्यस्य को अर्थः? अर्थापत्ति प्रतिषेधः तेन कृतः। प्रतिषेधः इति कस्य प्रतिषेधः? अर्थापत्ति प्रतिषेधः। अर्थापत्ति प्रतिषेधे प्रतिषेधाय अर्थापत्तिः आवश्यकी वा न वा? अर्थापत्तिः आवश्यकी। अर्थापत्तिं विना अर्थापत्ति प्रतिषेधः कथं भवति? न भवेत्। अर्थापत्तिम् अंगीकृत्य तस्य प्रतिषेधः क्रियते वा, अर्थापत्तिं स्वीकृत्य प्रतिषेधः क्रियते वा, अर्थापत्तिं विना अर्थापत्ति प्रतिषेधः क्रियते वा? तदेव उच्यते प्रतिषेध। इदानीं पूर्वपक्षिणः किमुच्यते? प्रतिषेधः, मम प्रतिषेधः सिद्धः, तस्य प्रामाण्यमस्ति इति तस्य आशयः। तदेव उक्तं तेन मुक्तखण्डम् उक्तम्। अनर्थापत्तौ अनेकान्तिकत्व अर्थापत्तिः अप्रमाणम् अनेकान्तिकत्वादिति मुक्तखण्डम् उच्यते। तदा तस्य को अर्थः? सा अर्थापत्ति प्रतिषेधमिच्छति, सोऽपि प्रतिषेधः सिद्धः प्रामाणिकः इति। यदि प्रामाणिकः तत्र किं भवति? प्रतिषेधस्य सर्वत्र प्रतिषेध्यं किमपि भवेत्। प्रतिषेध्यं विना प्रतिषेध असम्भवः। तद् प्रतिषेध्यं किं भवति? प्रतिषेध्यं किं भवति? तत्र अर्थापत्तिरेव भवति। अतः अर्थापत्तिम् अनङ्गीकृत्य अर्थापत्ति प्रतिषेधः न प्रवर्तते। अस्तु, तद् किमपि अस्तु, प्रतिषेधः भवति चेत् प्रतिषेधात् पूर्वं अर्थापत्तिर्वा अर्थापत्ते प्रामाण्यं वा किमपि अस्तु, तद् स्वीकर्तव्यमेव। अत्र घटः नास्ति इत्युक्ते घटं स्वीकृत्य एव वक्तव्यं। यदा ह्यस्तनेपि मया उक्तम्, ईश्वरविषये मया उक्तम्, ईश्वरः नास्ति इति वचने ईश्वरस्य ज्ञानं केनापि प्रकारेण आवश्यकं, तद्विना न भवति इति। एवमेव तद् प्रामाण्ये इत्युक्ते इदानीं प्रतिषेधस्य प्रामाण्यमिच्छति। तत्र प्रामाण्यशब्दः आगतः एव। प्रतिषेधस्य प्रामाण्यमिच्छति। प्रामाण्यमिच्छति चेत् तद् प्रतिषेधस्य प्रामाण्यं केन भवेत्? अर्थापत्तौ यत् प्रामाण्यमिव अस्ति, पूर्वपक्षेण अभिप्रायेण नास्ति, सिद्धान्त अभिप्रायेण अस्ति। अर्थापत्ति प्रामाण्येन एव अस्यापि प्रामाण्यं भवति। यतः अर्थापत्तिरेव अत्र प्रतियोगितः सम्बद्धः।
प्रतिषेध्यमेव अत एव यस्य निराकरणं भवति निराक्रियते प्रमाणान्तरेण निराक्रियते तदेव अत्र वक्तव्यं प्रमाणान्तरेण निराक्रियते इति किन्तु तस्य प्रतिषेध्यस्य अस्तित्वम् अङ्गीकरणीयमेव अतः अर्थापत्तिः अङ्गीकृता इति अस्ति तत् स्वीकुर्मः तत्र प्रामाण्यं केन भवति इति संशयः इदानीं प्रामाण्यं भवति वा न वा इति संशयः यदि प्रामाण्यं न इच्छामः प्रामाण्यं न इच्छामः इति तत्र प्रश्नः भवति केन हेतुना प्रामाण्यं न इच्छते यदि प्रामाण्यम् इच्छति चेत् तत्रापि प्रश्नः केन हेतुना प्रामाण्यम् इच्छते इति तत्र पुनः प्रत्यक्षेण वा अन्येन वा इति वक्तव्यम् अतः एव द्वितीयसूत्रे अर्थापत्तो अर्थापत्य अनर्थापत्तो अर्थापत्य अभिमानादिति सिद्धान्तेन उक्तं कुतः वस्तुतः अर्थापत्तिम् अज्ञात्वा एव तत्र प्रामाण्य निषेधं करोति यः पूर्वपक्षी कुतः इत्युक्ते यत्र कार्यं भवति तत्र कारणम् अवश्यं भवेत् इत्यत्र व्यभिचारः कुत्रापि नास्ति अनेकान्तिकत्वं नास्ति तत्र अनेकान्तिकत्वम् आरोप्य उच्यते अतः एव अर्थापत्तौ तु प्रामाण्यम् अस्ति एव कुतः कार्यकारणदृष्ट्या प्रवर्तते अर्थापत्तिरिति एवमेव एतावत्पर्यन्तं तदस्ति अतः तद् प्रामाण्ये प्रतिषेधस्य प्रामाण्ये अर्थापत्ति अप्रामाण्यं न भवति इति प्रतिषेधस्यैव प्रामाण्य स्वीकरणात् इति अतः अर्थापत्ति प्रामाण्य प्रतिषेध विषये अर्थापत्ति अप्रामाण्य यदि शक्यते तथा तो तस्य संभवः एव नास्ति कुतः इत्युक्ते पूर्वोक्त प्रकारेण यस्य अर्थापत्तेः प्रामाण्यम् अस्माभिरुक्तं कुतः इत्युक्तम् अनेकान्तिकत्व अभावादिति प्रतिषेध अप्रामाण्यं च अनेकान्तिकत्वादिति पूर्वस्मिन् सूत्रे अस्ति पंचमसूत्रे प्रतिषेध अप्रामाण्यं केन अस्ति अनेकान्तिकत्वात् अनेकान्तिकत्वादिति उक्तं सिद्धान्तिना अतः अर्थापत्ति प्रामाण्यं स्वीक्रियते चेत् अनेकान्तिकत्वं त्यक्तव्यं भवति अर्थापत्ति अप्रामाण्यं स्वीक्रियते चेत् अनेकान्तिकत्वं स्वीक्रियते इति चेत् विरुद्धः तत्र विरोधः भवति अर्थापत्तौ अप्रामाण्यं नास्ति अर्थापत्तौ यदि अप्रामाण्यम् अस्ति तदा चेत् अनेकान्तिकत्वे प्रामाण्यं भवेत् अनेकान्तिक अर्थापत्तो अनेकान्तिकत्वं न दृश्यते कुतः कारणं किम् अर्थापत्तिः यत्र प्रयुज्यते तत्र कार्यकारणसम्बन्धेनैव प्रयुज्यते अतः अनर्थापत्तो अनेकान्तिकत्वम् अस्ति अर्थापत्तो तत्र अनेकान्तिकत्वं नास्ति इति अतः पूर्वम् अर्थापत्ति अप्रमाणम् अनेकान्तिकत्वात् इति उक्तं यत् तत्र सामान्येन निषिध्यते निषेधः क्रियते तत् प्रामाण्ये च न अर्थापत्ति प्रामाण्यमिति एवमस्ति इतः परम् अनन्तरम् अभावविषये पूर्वपक्षसूत्रं प्रतिषेधस्य प्रामाण्यस्य अर्थः तदेव भाष्येऽपि उक्तम् अर्थापत्तेरपि कार्य उत्पादने कारणसत्तायाः अव्यभिचारो विषयः यः पूर्वोक्तः अर्थापत्तिरपि कार्य उत्पादने कारणसत्तायाः अव्यभिचारः विषयः न च कारणधर्मो निमित्तप्रतिबन्धात् कार्य अनुत्पादकत्वमिति तत्र अर्थापत्तिर्न प्रवर्तते यत्र कारणधर्मः निमित्तप्रतिबन्धेन कार्यं न उत्पादयति कार्यं कर्तुम् असमर्थं कारणं भवति चेत् तत्र अर्थापत्तिरेव नास्ति अतः व्यभिचारः तत्र न प्रवर्तते अतः अर्थापत्ति प्रतिषेध सिद्धौ अर्थापत्तेरेव प्रामाण्यं सिद्ध्यति इत्यर्थः एवं येनैव तत्सिद्धिः तेनैव अस्यापि सिद्धिरिति एका युक्तिः अन्यत्रापि प्रयुक्ता वर्तते येनैव तत्सिद्धिः तेनैव अस्माकम् अस्यापि सिद्धिः इति अग्रेपि पुनः चर्चां कुर्मः तद्विषये इदानीं प्रश्नाः सन्ति चेत् पृच्छन्तु अभावविषये पुनः चिन्तयामः
हम्म, हम्म, हम्म। न तथा नास्ति। तत्र अभिप्रायान्तरेण उक्तं। तत्र उद्देशः कः? सिद्धान्तस्य प्रमाणचतुष्टयस्य निराकरणं। निराकरणम् इत्युक्ते प्रमाणचतुष्टयमपि अस्ति, इतोपि अधिकानि प्रमाणानि भवन्ति इत्यत्र अभिप्रायः। अतः ऐदिह्य अर्थापत्ति संभव अभाव प्रामाण्यात् प्रामाण्यात् एतत् सर्वं प्रमाणं भवति इत्यतः तदपि अन्तर्भवति इत्यर्थः। तत्र अन्तर्भवति इति एकः विषयः, तद् सामान्येन उक्तम्। अनन्तरम् अर्थापत्तेः विषये किम्? अर्थापत्तिः प्रमाणमिति अङ्गीकृत्य तस्य अनुमाने अन्तर्भावः सिद्धान्तिना उक्तः। ततः एव पुनः तत्र उच्यते एवं चेत् अर्थापत्तेः अप्रमाणम् अनेकान्तिकत्वादिति उक्तम्, अन्तर्भावादिति। स एव पूर्वपक्षी इत्यपि आवश्यकता नास्ति। पूर्वपक्षे अन्यः अपि भवितुमर्हति। स एव वदति इति वक्तुं न शक्यते। तदापि परीक्षार्थं स एव वदति इति अपि वक्तुं शक्यते। अनुमानेन सिद्ध्यति। अनुमानेन सिद्ध्यति। न अवगतं वा? एतद् इदानीं प्रतिषेधः उक्तः। प्रतिषेधस्य प्रामाण्यमस्ति इति पूर्वपक्षिणः अभिप्रायः, किन्तु प्रतिषेधस्य प्रामाण्यं न भवति इति। प्रतिषेधः अप्रामाण्यं भवति इति सिद्धान्तिनः अभिप्रायः। एवं चेत् किं भवति? प्रतिषेधस्य निषेधः इति भवति। तत्र कारणं किमुच्यते? अर्थापत्ति अप्रामाण्य कारणं यदुक्तं पूर्वपक्षिणा अनेकान्तिकत्वम्, अर्थापत्ति अप्रामाण्य कारणं किमुच्यते? अनेकान्तिकत्व। अर्थापत्तिः अप्रामाणम् अनेकान्तिकत्वादिति सूत्रम्। तद् न भवति इति। किं न भवति? अर्थापत्तेः अप्रामाण्यं न भवति इत्यतः भवतः प्रतिषेधमेव अप्रामाण्यं जातम्। प्रतिषेधस्य विषयः एव नास्ति इति। विषयं विना प्रतिषेधति चेत् कथं प्रमाणं भवेत्? अतः अर्थापत्तेः अप्रामाण्यकरणाय प्रवृत्तस्य प्रतिषेधस्यैव अप्रामाण्यं जातम् इत्यर्थः। अतः तदप्रामाण्यम् इति, प्रतिषेधस्य अप्रामाण्यम्। तत्र विषयः नास्ति। वस्तु अवश्यम् आगतवन्तः, किन्तु केनापि न उच्यते अहं स्वर्गात् आगतः इति। तत्र प्रमाणं किम्? आगतवन्तः सर्वे वयं तस्मादेव आगतवन्तः इति इदानीं मन्यामहे, किन्तु अहं ततः आगतवन्तः इति स्मरति वा? स्मरणमस्ति वा? न सुखम् आसीत् इति अनुभवः। इदानीं सुषुप्तौ अपि सुखमस्ति। सुखं तदा आसीत् इति कथं स्मरणं कथं भवति? स्मरणमस्ति वा? मम स्वर्गे सुखमासीत् इति स्मरणमस्ति वा? भवता स्मरति वा तत्? तद् सुखस्य अभावः अस्ति। मम प्रश्नः कः? यदा इदानीं कोच्चि नगरं गत्वा अहम् आगतः अत्र इति अहं स्मरामि। कोच्चि नगरे एतत् सर्वं मया दृष्टं, प्राप्तं, भक्षितं, चिन्तितं, कृतं, सर्वं कृत्वा ततः इतः अत्र अस्मि, इदानीम् आगतवान् अस्मि। तो तादृशं सुखम् अत्र न लभते, अथवा ततोपि अधिकम् अत्र सुखं लभते इत्यादि अन्यः विषयः। किन्तु एतावत् पर्यन्तं ततः अत्र आगतम् अहम् आगतः इति तादृशी स्मृतिर्नास्ति कस्यापि इत्यत्र अर्थः।
तदेव शास्त्रमेव प्रमाणमत्र। अस्य तात्पर्यं किम्? अस्माकम् अनुभवः अत्र न प्रमाणम्। अतः नास्तिकै किम् उच्यते? स्वर्गादिकं नास्ति, कुतः कस्यापि अनुभवः नास्ति, केवलं शास्त्रे यदस्ति तदेव अस्ति। क्षीणे पुण्ये मर्त्यलोकं विशन्ति इति शास्त्रप्रमाणं। बहवः पुनर्जन्म न अङ्गीकुर्वन्ति, तत्र किं भवेत्? पुनर्जन्म नास्ति इति वदन्ति, अतः क्षीणे पुण्ये मर्त्यलोकं विशन्ति इति वक्तुं न शक्यते। अतः अनुभवः नास्ति इति नास्तिकानाम् अभिप्रायः। लौकिके लोके यद् दृश्यते तत्र साक्षात् अस्माकम् अनुभवः, सुखदुःखादीनां वा अनुभवः साक्षादेव भवति। तादृशः अनुभवः अथवा अनुभवजन्यज्ञानं स्मृतिर्वा स्वर्ग नरकादि विषये न लभ्यते। तदस्ति, तदा अत्रापि कुर्वन्तु, नाम सर्वेपि कुर्वन्तु, तत्र दोषः कोऽपि नास्ति। तदा तस्य अन्वेषणं कुर्वन्ति इति न, तद् नष्टमित्यत्र प्रमाणं नास्ति इत्यर्थः। सुखं नष्टमित्यत्र किं प्रमाणं, कथं वक्तुं शक्यते इति प्रश्नः। न दुःखमस्ति इति अत्रापि भवितुमर्हति। नष्टमपि पुनः नष्टविषये अन्वेषणं भवति इत्यादिकं तत्र प्रमाणं नास्ति इत्यर्थः। अतः शास्त्रमेव प्रमाणं। यत् अस्माकं शास्त्रीये ग्रन्थे यदुच्यते अलौकिकविषये, एते विषयाः अलौकिकविषयाः, लौकिकविषयाः लौकिकानां ज्ञानं नास्ति अस्मिन् विषये। अलौकिकविषये यत् आप्तवचनं शास्त्रवचनं तस्मात् शास्त्रं प्रमाणं ते, शास्त्रमेव प्रमाणं। शास्त्रे एवं वदति चेत् सत्यं भवति इति अस्माभिः अङ्गीकार्यं, तदनुसारेण कर्म करणीयम्। अतः यतः स्मृतिर्भवति चेत् का दोषः इत्युक्ते, इदानीं पूर्वस्मिन् जन्मनि भवान् कः आसीत् इति स्मृतिर्यदि इदानीम् आयाति चेत्, इदानीं स्मृति अहं तत्र किमपि आसम् इति स्मृतिर्भवति चेत् सोऽपि दोषः। कुतः इत्युक्ते अस्मिन् जन्मनि अत्र स्थितः कश्चन तद् कार्यं कर्तुं न चिन्तयति। तत्र अहं पूर्वं तु राजा आसम्, अतः मम राज्यं कुत्र अस्ति, इदानीं तत्र गमिष्यामि इति कृत्वा तत्र गम्यते चेत् किं भवेत्? अतः ईश्वरेणेव तथा व्यवस्था कृता अस्ति। पूर्वजन्मनः स्मरणमेव न भवेत् अस्मिन् जन्मनि। कदाचित् कुत्रचित् कस्यापि भवेत् विशेषरूपेण, तद् बहवः तदा स्मरन्ति, किन्तु ये स्मरन्ति तेषां समस्याः एव भवन्ति। अस्मिन् जन्मनि यत् सञ्जातं, यत् किञ्चित् कर्मणा प्राप्तं, तेन सन्तोष्टव्यं भवति। इतः परं कुत्र गन्तव्यमिति निश्चित्य अत्र कर्म कर्तुं शक्यते। कुत्र वा गन्तव्यमिति निश्चित्य, स्वर्गं वा गन्तुमिच्छति अथवा अन्यत्र वैकुण्ठलोके वा अन्येषु लोकेषु वा अथवा मोक्षं वा प्राप्तुमिच्छति, तदनुसारेण कर्म साधनादिकं कर्तव्यं, तावदेव। अग्रे तद् भवति इति तत्र विश्वासः, अस्माकं विश्वासः भवति। प्रमाणं किमपि लभ्यते, तत्र शास्त्रेषु उक्तमस्ति स्वर्गस्थितानाम् इह जीवलोके इत्यादि लक्षणानि उक्तानि सन्ति। तद्विषये इदानीं न वच्मि, किन्तु लक्षणानि सन्ति। लक्षणं दृष्ट्वा एषः स्वर्गादागतः इति वक्तुं शक्यते, तस्य स्वभावं दृष्ट्वा। नरकादागतस्यापि स्वभावः भवति इति तत् शास्त्रे उक्तमस्ति। एवमस्ति, पुराणेषु शास्त्रेषु अस्ति, स्वर्गस्थितानाम् इह जीवलोके चत्वारि चिह्नानि भवन्ति देहे इत्यादि वाक्यमस्ति। किन्तु तत् अस्मत् केवलं ज्ञानाय भवति इति तेषाम् अभिप्रायः। इदम् अयं मम अभिप्रायः न, पूर्वपक्षिणाम् अभिप्रायः। तत्र स्वर्गलोकादिकं केवलं कल्पना एव इति नास्तिकाः वदन्ति। मम अभिप्रायः यदि शास्त्रानुसारेण एव भवति। शास्त्रे यदुक्तं तदस्ति एव, अवश्यमस्ति। स्वर्गः अपि अस्ति, नरकोऽपि अस्ति। अत्र यदा पक्षपरिवर्तनं भवति अत्यन्त सूक्ष्मतया द्रष्टव्यम्। अतः पूर्वपक्षः आयाति चेत् तद् मम पक्षः नास्ति, पूर्वपक्षत्वेन आयाति। इदानीं द्वयोः पक्षयोः मध्ये चर्चा भवति,
अहमेव पूर्वपक्षमपि वदामि, अहमेव सिद्धान्तपक्षमपि वदामि। अतः मध्ये अहं वदामि इति मा चिन्तयतु। पूर्वपक्षस्य अभिप्रायं वदामि इति पूर्वपक्षत्वेन। द्वयोः पक्षयोः भवति चेत् सम्यक् भवति, यदि विभज्य भवति चेत्। किन्तु कदाचित् पूर्वपक्षसूत्रं किमिति अपि ज्ञातुं न शक्यते। भवितुमर्हति। गुरुत्वसिद्ध्यर्थं संस्कृतभाषाज्ञानम् आवश्यकमिति अस्माकं शास्त्रे, अस्माकं सनातनधर्मे तथा नास्ति। संस्कृतज्ञानम् अस्ति चेत् शास्त्राणां अन्येषां शास्त्राणां ज्ञानं सम्यक् प्रकारेण साक्षात् पठित्वा ज्ञातुं शक्यते। अन्यथा व्याख्यानानि दृष्ट्वा ज्ञातव्यं भवति संस्कृतज्ञानं नास्ति चेत्। किन्तु गुरुत्वे इदानीम् आचार्याः गुरवः भवन्ति, भाषानुसारेण न भवन्ति। तेषां ज्ञानमस्ति चेत् गुरुत्वं तेषामस्ति एव। बहवः एतादृशाः गुरवः आसन्, अद्यत्वेपि सन्ति, ये संस्कृतं न जानन्ति किन्तु सामान्यभाषया एव वदन्ति। पूर्वकाले तु गौतमबुद्धः अपि एवमास। गौतमबुद्ध, बौद्धमतस्थापक गौतमबुद्धः, तेपि पाळिभाषायामेव वदन्तः स्म, संस्कृतभाषायां प्रयोगं न कृतवन्तः। ते जानन्ति वा न जानन्ति वा इति न, किन्तु तादृशः नियमः कोऽपि नास्ति। संस्कृतेनैव वक्तव्यमिति न। बहवः गुरवः संस्कृतेन न वदन्ति, तदपि ज्ञानमस्ति। किन्तु संस्कृतेन अस्ति चेत् सर्वशास्त्रज्ञानं सरलतया भवति इति, तत्तद्भाषानुसारेण। ॐ श्री गुरुभ्यो नमः। हरिः ॐ।